शासिन्नुपरिदयः त्रिसप्तः समिदः कृता देवायज्ञं तन्वानः अबद्धं पुरुषं वशं तं यज्ञं बहिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा जयन्ता साध्या हृदयस्य हे तस्मदज्ञानः सर्वभूतः संवृतं वृषदाज्यम् अशोकंस्तागं चक्रेः आरण्यान् वायुव्यान् ग्रामस्य हे तस्मदज्ञाः सर्वभूतः ऋतस्सामानि जग्निरेः चन्दागुंसीरग्निरे तस्मात् तस्मादजायत तस्मादस्वा अजायन्त एकेतो भजाततः गावोह जग्निरे तस्मात् तस्माज्जाता अजावजः यत्पुरुषं व्यदतुको कविराविवकल्पयन् मुखं किमस्य कौ गावो रूपाय उच्यते ब्राह्मणो ह्यस्य मुखमासीत् बाहुराजन्यकृतः ऊरो तदस्य द्वेषः अर्चागुं शूद्रो अजायतः चन्द्रमामनसो जातः चक्रसूर्यो अजायतः मुखादिन्द्राच्चाग्निश्च प्राणद्वायुरजायतः नाभ्या आसीदन्तरिक्षं शीर्ष्णौजो समवर्तत लज्जाः त्वमेतशोत्रदाः त्वं तथा लोकागुम्मकल्पयन् वेदाः वेदं पुरुषं महन्तम् आदित्यवर्णं तपदस्तु पारे सर्वाणि रूपाणि विचित्रधीरः नामानि कृत्वा गदन् यदास्तेः दाता पुरस्ताद्यमुदा जहार चक्रप्रविद्वां प्रददस्तु दस्रः सा एवं विद्वान् नमृतैः भवति नान्यपन्थारयणाय विद्यते यज्ञेन यज्ञवदयन्त देवान् तानि धर्माणि प्रथमान्यासन् देहनागं महिमानः सजन्ते यत्र पूर्वा साध्या सन्ति देवा अद्य सम्भूतपृथिव्यैरसत्य विश्वकर्मणः समवर्ततादि तस्य विविधरूपवेदि तत्पुरुषस्य विश्वमाधारमग्रेः वेदाः वेदं पुरुषं महन्तम् आदित्यवर्णं तपदस्तु पारे सर्वाणि रूपाणि विचित्रधीरः नामानि कृत्वा वदन् यदास्तेः दाता पुरस्ताद्यमुदा जहार चक्रप्रविद्वां प्रदस्रः सा